प्रचोदिता येन पुरा सरस्वती वितन्वता अजस्य सतीं स्थितिं हृदि स्वलक्षणा प्रादुरभूत् किलस्यतः समे ऋषीणां वृषभः प्रसीदताम् भूतैर्महद्भिः य इमः पुरो विभुः निर्मायशेते यदमूषु पूरुषः भुङ्क्ते गुणान् षोडशात्मकः सो अलङ्कृषीष्ट भगवान् वचांसि मे तदभूत्। नमस्तस्मै भगवते वासुदेवाय वेदसे पपुः ज्ञानमयं सौम्याः यन्मुखाम्बुरुहासवम्। अनन्तरम् इदानीं वदति नमस्तस्मै भगवते वासुदेवाय वेदसे। इदानीं भक्ति अतिशयेन श्रीकृष्णं नमस्कारं करोति। नमति अयं हे सौम्याः ज्ञानरूप सोम अर्हाः इत्यर्थः। सौम्याः सोम अर्हाः इत्यर्थः। सोमपान अर्हाः सोमः इति कस्य नामधेयं? सोम इत्यस्य कस्याश्चित् लतायाः रसः सोमरसः इत्युच्यते। सौम्याः इत्य अयमपि एको अर्थः वर्तते। सोमरस अर्हाः सौम्याः इत्यर्थः। परन्तु अत्र सौम्याः इत्यस्य सोमरसः इति अत्र संबोधनं न क्रियते। इदानीम् इदं तु ज्ञानयज्ञं वर्तते। अत्र ज्ञानयज्ञे भागिनः सन्ति। अतः ज्ञानरूप सोम अर्हः के उद्धवादयः। ज्ञानरूप सोमरसं पातुम् अर्हः सन्ति के उद्धवादयः। एवञ्च नमस्तस्मै भगवते वासुदेवाय वेदसे पपुः ज्ञानमयं सौम्याः यन्मुखाम्बुरुहासवम्। हे सौम्याः इति उद्धवादयः ज्ञानमयं ज्ञानरूपं पपुः ज्ञानरूपम् आसवं पपुः यस्मुखाम्बुरुहासवं यस्य श्रीकृष्णस्य मुखाम्बुरुहे वक्त्रकमले विद्यमानम् आसवं नाम मकरन्दम्। भगवतः श्रीकृष्णस्य मुखारविन्दाद्यन्निसृतं मकरन्दं वर्तते। तादृशं मकरन्दं पपुः पानं चक्रुः के उद्धवादयः। मकरन्दं नाम कीदृशं मकरन्दं? ज्ञानरूपं मकरन्दम्। अर्थात् साक्षात् श्रीकृष्णः उद्धवान् उद्दिश्य उपदेशं चकार उपदिदेश। एवञ्च श्रीकृष्णमुखकमलात् निःसृतं यन्मकरन्दं वर्तते ज्ञानरूपं मकरन्दं वर्तते तत् उद्धवादयः पानं कृतवन्तः। तदेव उच्यते पपुर्ज्ञानमयं सौम्याः यन्मुखाम्बुरासवम्। अतः मकरन्दं वासुदेवाय वसुदेवकुमाराय वेदसे भक्ताभीष्टकर्त्रे तदुच्यते। अतः इदानीं वयं नमस्कुर्मः। यः अस्माकं ज्ञानम् उपदिश्यते स एव लोके अस्माकम् अत्यन्तं श्रेष्ठतमो भवति। कश्चित् आहारं प्रददाति तत् एकदिनपर्यन्तं भवति। सायङ्काले पुनः क्षुत् बाधते। अतः यः पुरुषः यः ज्ञानी अस्माकं ज्ञानरसं पाययति स तु लोके अत्यन्तं प्रियतमः भवति, श्रेष्ठो भवति। श्रीकृष्णः उद्धवादीन् उद्दिश्य भगवत्तत्त्वाख्यम् अमृतरसं दत्तवान्। अतएव नमो नमो भगवते वासुदेवाय वेदसे तस्मै नमः। वेदसे वेदसे अर्थः कः?
ಭಕ್ತಾನಾಂ ಯದಭೀಷ್ಟಂ ವರ್ತತೆ ತದಭೀಷ್ಟಂ ಶ್ರಾವತಿ ಯಾ ಸಹ ವೇದಾಹೇ ಅತಃ ವೇದಸ್ಯೆ ಭಕ್ತ ಇಷ್ಟಕರ್ತೃ ತಸ್ಮೈ ವಾಸುದೇವಾಯ ವಾಸುದೇವಕುಮಾರಾಯ ನಮಃ ಸಂಪನ್ನಾಯ ನಮೋ ನಮಸ್ಕಾರः इति इदानीम् उच्यते। पुनः अपरः अर्थः कः अस्य इत्यत्र देवकीनन्दनं कटाक्षीकृत्य इदानीं नमति। आसवं नाम मकरन्दम् अथवा मधु इति अर्थः भवति। मधु इत्यस्य अर्थः कः? हनि। मकरन्दं हनि इत्येव तस्य अर्थः। तस्मै वेदसे कर्तृ वासुदेवाय भगवते नमः। सौम्याः इति केषां सम्बोधनं कृतम्? उद्धवादयः। ज्ञानमयं मुखाम्बुरः आसवं पपुः तस्मै वेदसे। वेदसे इत्यस्य अन्यः अर्थः वर्तते। वेदाः वेदसो वेदसा वेदसे इत्यस्य तत्र कंसादि असुरहन्त्रे इत्यपि अर्थः भवति। अतः वेदसे इत्यस्य कंसादि असुराणां हन्तको भवति कः? श्रीकृष्णः। तस्य तस्मै वासुदेवाय शौरये नमः इति वा अर्थं कर्तुं शक्यते। अथवा एवं वक्तुं शक्यते। सौम्याः इत्यस्य नारदादयः इत्यर्थः। हे सौम्याः, सौम्याः अत्र संबोधनं न, सौम्याः नारदादयः ज्ञानमयं ज्ञानप्रतिपादकं भागवतं नाम पुराणं यन्मुखाम्बुरुह वासवम् आसवं यन्मुखाम्बुरुह आसवं यस्य भगवतः वेदव्यासस्य अम्बुरुह कमलात् निःसृतम् आसवं पपुः तस्मै वेदसे नमः वेदव्यासाय नमः इति अर्थः। सोऽपि वासुदेवः भगवान् एव सर्वत्र व्याप्तो वर्तते तस्मै नमः इति अर्थः। अथवा तस्मै वेदसे इत्यस्य वेदाः वेदसो वेदसः इति तत्र वेदशब्दः अमरकोशे चतुर्मुखब्रह्मणि प्रयुक्तः। अतः तस्मै भगवते वेदसे इत्यस्य चतुर्मुखाय इत्यर्थः। कीदृशाय? वासुदेवाय। वासुदेवाय इत्यस्य अर्थः कः? वसुदेवस्य किम् अयं पुत्रो वा? चतुर्मुखब्रह्मा नैव। एवञ्च वासुदेवाय इत्यस्य अन्वयः कथं भवति? चतुर्मुखाय इति यदि अर्थः स्वीक्रियते तर्हि वासुदेवाय इत्यस्य अन्वयः कथम् इति चेत् वासुदेवो नाम साक्षात् नारायणः। नैव वासुदेवः कः? नारायणः। अतः वासुदेवो वसुर्वसुमनः सत्यः इति तत्र वसुदेवः इति शब्दः भगवते नारायणे वर्तते। अतः नारायणपुत्राय वासुदेव इत्यस्य नारायणपुत्राय चतुर्मुखाय ब्रह्मणे नमः इत्यर्थः अत्र भवति। शौरेः पुत्रोऽपि शौरिः, शौरेः पुत्रः शौरिः इति यथा भवति तद्वदेव नारायणस्य पुत्रौ वसुदेवस्य पुत्रः वासुदेवः, वासुदेवस्य पुत्रः वासुदेवः एव। ज्ञातं वा? अत्र सारस्यं किं ज्ञातं वा? वसुदेवस्य पुत्रः वासुदेवः श्रीकृष्णः। वासुदेवः कः? श्रीकृष्णः नारायणः। वासुदेवस्य पुत्रः कः? चतुर्मुखब्रह्मा। वासुदेवस्य पुत्रः कः? वासुदेवः एव। अतः एवं रूपः यथा इदानीं शौरिः इति भवति। शौरेः पुत्रः कः?
शूरराजस्य पुत्रः शौरिः। शौरेः पुत्रः कः? शौरिः एव भवति। तद्वदेव अत्र वसुदेवस्य पुत्रः वासुदेवः। वासुदेवस्य पुत्रः कः? वासुदेवः एव भवति। अतः वासुदेवाय इत्यस्य चतुर्मुखब्रह्मणे इत्यर्थः संगच्छति। अनन्तरं सौम्याः इत्यस्य अपरः अर्थः व्यासादयः इत्यर्थः। सौम्याः व्यासादयः तस्मै वेदसे इत्यस्य विधिपुत्राय, तस्मै वेदसे विधिपुत्राय नारदाय वासुदेवाय वासुदेव भक्ताय इत्यर्थः। वासुदेवाय इत्यस्य वासुदेव भक्ताय, सौम्याः इत्यस्य अपरः अर्थः वैशम्पायनादयः तस्मै वासुदेवाय इत्यस्य वासुदेव अवताराय व्यासाय नमः इत्यर्थः। अत्र वेदसे इत्यस्य भारतादिशास्त्रकर्त्रे इत्यर्थः। वेदाः इत्यत्र वेदशब्दस्य शास्त्रकर्तृत्वम् अर्थः। अतः भारतादिशास्त्रकर्त्रे वासुदेवाय व्यासाय वासुदेव अवताराय व्यासाय नमः इत्यर्थः। एवञ्च कोशे सौम्याः इंद्रादयः ज्ञानमयं ज्ञानप्रतिपादकं भागवतं नाम पुराणम् यन्मुखाम्बुरुहात् तस्मै वेदसे वर्तते। अत्र एवं नमस्तस्मै भगवते वासुदेवाय वेदसे पपुर्ज्ञानमयं सौम्या यन्मुखाम्बुरः वा यन्मुखाम्बुरुः आसवम्। एतदेव आत्मभूराजन् नारदायेति पृच्छते वेदगर्भो अर्थात् सर्वं यदा हरिरात्मनः स्वाभीष्टदेवताप्रसादं प्रार्थ इदानीम् अर्थयित्वा साम्प्रतं परीक्षित प्रश्नं प्रतिवक्तुं परीक्षित प्रश्नस्य उत्तरं वक्तुम् इदानीम् उपक्रमते। एतदेव आत्मभूराजन्, हे राजन् इति परीक्षित राजानम् उद्दिश्य इदानीं हे राजन् इति शुकाचार्यः वदति। एतदेव आत्मभूराजन् नारदाय इति पृच्छते वेदगर्भो अभ्यदात् सर्वं यदा हरिरात्मनः। हरिः साक्षात् कृष्णः आत्मनः स्वस्य यत् पुराणम् आह आत्मभूः परमात्मपुत्रः वेदगर्भः ब्रह्मा तदेतत् सर्वम् इति प्रश्न प्रकारेण उच्यते नारदाय अभ्यात्। अतः तदेतत् सर्वं वेदगर्भः ब्रह्मा पुरा नारदाय सर्वम् अकथयत् अभ्यधात् इत्यर्थः। अर्थात साक्षात् हरिः ब्रह्माणम् उद्दिश्य स्वकीयं सर्वम् अपि पुराणं भागवतादिकं पूर्वं ब्रह्मणे प्राह। स तु ब्रह्मा चतुर्मुखः सः वेदगर्भः परमात्मपुत्रः भवान् इदानीं पृच्छति मां प्रति पृच्छन् वर्तते। तथैव पूर्वं नारदः प्रश्नान् कृतवान् ब्रह्माणम् उद्दिश्य यथा ब्रह्मा तद्वदेव अहम् इदानीं तव प्रश्नान् अहम् उत्तरयितुं समर्थः, अहम् उत्तरं वदामि इति शुकाचार्यः राजानम् उद्दिश्य वदति। अतः प्रश्नप्रकारेण पृच्छते नारदाय अभ्यधात्
पूर्वं चतुर्मुख ब्रह्मा प्रश्नानां यथा उत्तरं दत्तवान् अर्थव्यत्यासः नास्ति इत्येव शब्दः। एवञ्च शुकाचार्यम् उद्दिश्य राजा यथा प्रश्नं कृतवान् तथैव पूर्वं नारदः ब्रह्माण्डम् उद्दिश्य प्रश्नं कृतवान्। परन्तु वाक्ये त्वया यथा कृतः प्रश्नः तथैव नारदः ब्रह्माण्डम् उद्दिश्य प्रश्नं कृतवान् इत्यस्मिन् विषये त्वया यद् वाक्यम् उक्तं तदेव नारदेन ब्रह्माण्डमुद्दिश्य न उक्तम्। त्वया यमर्थं स्वीकृत्य प्रश्नः कृतः तमेव अर्थं स्वीकृत्य नारदः ब्रह्मसमीपे प्रश्नं कृतवान् इत्येव अर्थः। पुनः तदेव वाक्यम् इति अर्थः। अस्य वाक्यम् अन्यदेव तस्य वाक्यम् अन्यदेव। एवञ्च शब्दानां प्रयोगे वाक्ये व्यत्यासो वर्तते परन्तु अर्थव्यत्यासः नास्ति। त्वया यद्विषयकः प्रश्नः कृतः तद्विषयकः प्रश्नः एव पूर्वं नारदेन विहितः इत्युच्यते। एवञ्च आदौ नारायणेन ब्रह्मणे प्रोक्तम्। एवञ्च भागवतं यद्वर्तते तद्भागवतं पूर्वं साक्षात् श्रीमन्नारायणः नारदाय कथितवान्। ब्रह्मणा ब्रह्मा पुनः नारदाय उक्तवान्। नारायणः ब्रह्मामुद्दिश्य उक्तवान्, ब्रह्मा पुनः नारदाय कथितवान्। नारदः वेदव्यासस्य समीपमागत्य एतावत्पर्यन्तम् एतत् सर्वं मम ज्ञातं वर्तते इति निवेदितवान्। न पुनः नारदः वेदव्यासं प्रति उपदिष्टवान् इति नारदः वेदव्यासस्य समीपमागत्य यद्यन्मया ज्ञातं गृहीतम् अभ्यस्तं तत्सर्वं भवतां पुरतः निवेदयामि इति निवेदनं केवलं कृतवान्। व्यासेन किं व्यासः इदानीं शुकाचार्यः वदति भगवान् श्री वेदव्यासः मम पिता वर्तते स तु व्यासः मह्यम् उद्दिश्य श्रीमद्भागवतम् उक्तवान्। तदहम् इदानीं परिहात्वेन अहम् इदानीं त्वत्कृते इदानीम् अहं भागवतं वदामि इति शुकाचार्यः इदानीं भागवतं वक्तुं प्रवृत्तः। एतदेव आत्मभूराजन् नारदाय इति उच्यते। तदेव उच्यते एतदेव आत्मभूः साक्षात् ब्रह्मा हे राजन् पृच्छते नारदाय। अनन्तरं वेदगर्भः अभ्यदात् तत्सर्वं हरिः आत्मनः पुराणं हरिः पूर्वं ब्रह्मणे अकथयत्। ब्रह्मा इदानीं नारदाय अकथयत्। नारद पुनः मत्समीपमागत्य सर्वम् उक्तवान्। तदानीं वेदव्याससमीपं गत्वा तत्र सर्वम् उक्तवान्। वेदव्यासः नारदाय अवोचत्। अनन्तरं वेदव्यासः मां प्रति पुत्रं मां प्रति उक्तवान् अहं पुनः त्वां प्रति सर्वं कथयामि इति शुकाचार्यः परीक्षितुद्दिश्य भागवतं वक्तुं प्रवृत्तवान्। देवदेव नमस्तेस्तु भूतभावनपूर्वज तद्विजानीहि यज्ञानम् आत्मतत्त्वनिदर्शनम् यद्रूपं यदधिष्ठानं यतः सृष्टमिदं विभो यत्संस्थं यत्प्रं यच्च तत्तत्त्वं वद तत्त्वतः इति नारदः इदानीं वक्तुम् उपक्रमते। अर्थात् इदानीं वेदगर्भः नारद तयोः संवादः इदानीं
इदानीम् उच्यते। आख्यायिका कथनव्याजेन इदानीं ग्रन्थादौ यत् प्रतिज्ञातं जगज्जन्मादिकारणत्वलक्षणं तत् पुनः केवलं भगवन्निष्ठम् इति सप्रपञ्चम् इदानीम् अस्मिन् अध्याये एतत् सर्वं प्रतिपाद्यते। तत्र नारदः ब्रह्माणम् उद्दिश्य यत् प्रश्नं चकार तदिदानीम् उच्यते। देवदेव नमस्तेऽस्तु भूतभावनपूर्वज तद्विजानीहि यज्ञानम् आत्मतत्त्वनिदर्शनम् इति सः इदानीं वक्तुं प्रमते। हरे नमः। श्रीकृष्णार्पणमस्तु। हरये नमः। हरे नमः। धन्यवादः। धन्यवादः। धन्यवादः।